अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। श्रीलंका देशस्य यात्रायामस्ति प्रधानमन्त्री नरेन्द्र मोदी। गतदिने कोलंबो नगरे प्राप्तस्य प्रधानमन्त्रिणः भव्यं स्वागतं समाचरितम्। अद्य श्रीलंका देशस्य राष्ट्रपतिना अनुरा कुमारा दिसानायके इत्यनेन समं भवेत् तदीयाः द्विपक्षीयाः वार्ताः। गृहमन्त्रिणः अमितशाहस्य अद्य बस्तर यात्रा। राज्यस्य नक्सल प्रभावित जनपदानां विभागीय सुरक्षोपवेशने सम्मिलितः भवेत्। मातुः दन्देश्वरीति मन्दिरे दर्शनं कुर्यात्। तावत् बस्तर पण्डुं कार्यक्रम माध्यमेन बस्तरवासिभिः समं कुर्यात् असौ संवादम्। अद्यतः देहल्यां प्रवर्तेत आयुष्मान भारत योजना। एप्रिल मासस्य 10 दिनाङ्कं यावत् 1 लक्ष लाभार्थिनः एतस्यां योजनायां योक्तुं लक्ष्यं। निर्धनेभ्यः प्राथमिकता। मन्त्रिमण्डलोपवेशने महत्वपूर्णाः निर्णयाः स्वीकृताः। रेलपट्टिकायाः विस्ताराय प्रायः 18,500 कोटि मूल्यस्य 4 परियोजनानां स्वीकृतिः। वाइब्रेंट विलेज प्रोग्राम इत्येतस्य द्वितीयचरणाय हरितपताका। अन्ते तावत् अद्य चैत्र नवरात्रस्य अष्टमी। देशस्य मन्दिरेषु प्रातः एव भक्तेषु महान् सम्मर्दः। नवरात्रस्य उत्साहोल्लासकाले रामनवमी पर्वणः सज्जताः प्रवर्तमानाः सन्ति। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी श्रीलंका देशस्य यात्रायां गतः अस्ति। असौ अद्य श्रीलंका देशस्य राष्ट्रपतिम् अनुरा कुमारा दिसानायके इत्यमुं मिलेत्। अत्रान्तरे द्वयोः देशयोः मध्ये रणनीतिकसहयोगम्, आर्थिकविकासम् अथ सांस्कृतिकादानप्रदानं च अवलम्ब्य चर्चा भविष्यति इति सम्भाव्यते। एतदतिरिच्य प्रधानमन्त्री नरेन्द्र मोदी श्रीलंका यात्रावधौ भारतीय शान्तिरक्षासेनायाः सैनिकानां स्मरणे निर्मितं स्मारकम् उपेत्य भारतीय सैनिकेभ्यः श्रद्धाञ्जलिम् अर्पयेत्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी थाईलैंड देशस्य यात्रां सम्पाद्य गतदिने श्रीलंका देशं प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः परम्परागतरीत्या भव्यं स्वागतं समाचरितम्। स्वागतार्थं समागतं जनसमूहं प्रति प्रधानमन्त्रिणा आभारः प्रकटितः। तावत् श्रीलंकादेशे प्रधानमन्त्री मोदी रामायणग्रन्थे आधारितप्रस्तुतेः अवलोकनं कृतवान्। सममेव भव्य प्रस्तुत्यर्थं प्रधानमन्त्री नरेन्द्र मोदी नलिन गंगवारी अनुरा कठपुतली इति संस्थायाः प्रशंसां कृतवान्। एतदतिरिच्य प्रधानमन्त्री तत्र महापुरुषं श्रीमन्त शङ्करदेवं श्री माधवदेवस्य विचारान्, सङ्गीतपुस्तकानि, भारतीयकथाः, पालीभाषायाम् अनूदितं गीतगोविन्दमपि अवलोकितवान्। अत्रान्तरे प्रधानमन्त्री कथितवान् यत् एतत् सांस्कृतिकं बन्धनं सदैव उत्कर्षतां प्राप्नुयात् इति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी कार्यक्रमे सहभागितां कृतैः कलाकारैः, लेखकैः, विद्वद्भिः च समं संवादं कृत्वा तदीयकलाः प्रशंसितवान्। ये जयदेव का गीत गोविंद है, उसमें दशावतार सूत्र हमने पाली में ट्रांसलेट किया है। वो हमने प्रधानमंत्री को दिखा दिए थे। वो बताए थे बहुत अच्छा काम है, क्योंकि पाली अभी क्लासिकल लैंग्वेज से मान्यता दी है, इसलिए वो बहुत खुश हो गया। बहुत धन्यवाद दिया, बधाई दिया। प्रधानमन्त्री नरेन्द्र मोदी स्वकीये सामाजिकपटले एक्स इत्यत्र सर्वेषाम् आभारं प्रकटितवान्। प्रधानमन्त्री उक्तवान् यत् कोलंबो इत्यत्र वर्षासु अपि भारतीयसमुदायेन विहिताय भव्यस्वागताय आभारी अस्मि। तत्रैव रामायणाधृतप्रस्तुतेरवलोकनमपि कृतम्। केन्द्रीय गृहमन्त्री अमितशाहः अद्य छत्तीसगढ़े बस्तरयात्रायां स्यात्। अमितशाहः रायपुरे समीक्षोपवेशनं कुर्यात्। सहैव अमितशाहस्य बस्तरे मातृदन्तेश्वरी मन्दिरे पूजनस्य दर्शनस्य च कार्यक्रमः अस्ति। एतदतिरिच्य असौ बस्तर पण्डुं 20-25 इत्येतस्मिन् कार्यक्रमे सम्मिलितः स्यात्।
जनजातीय कला संस्कृति निधिं पुनर्जीवितं कृत्वा एतस्य देशविदेशेषु च प्रचारं परिज्ञानं च करणाय एतस्य कार्यक्रमस्य आयोजनं विधीयते। इतः पूर्वं थाईलैंड देशं गतः प्रधानमन्त्री नरेन्द्र मोदी तत्रत्यं राज्ञं मिलितवान् आसीत्। बैंकॉक नगरस्य दुसिताख्ये प्रासादे समाचरिते मेलनावधौ भारत थाईलैंड देशयोः मध्ये समन्वित सांस्कृतिकरिक्थेषु विचारादानप्रदानं समाचरितम् आसीत्। आन्द्रेस् टेनिन् इत्येतस्याः अन्ताराष्ट्रीय चलच्चित्र प्रतियोगितायाः एतस्य वर्षस्य विजेतॄणां प्रदर्शन्याः आयोजनं शुक्रवासरे नवदेहल्याः ऑल इंडिया फाइन्स आर्ट्स एंड क्राफ्ट्स सोसाइटी इत्यत्र अभवत्। कार्यक्रमे प्रसारभारत्याः अध्यक्षः नवनीत कुमार सहगलः मुख्य अतिथिरूपेण उपस्थितः आसीत्। अस्यां प्रतियोगितायाम् एतद्वर्षे 36 देशेभ्यः प्रायः 2000 युवानः प्रतिभागितां कृतवन्तः। तेभ्यः 10 विजेतृषु भारत, बांग्लादेश, इटली, रूस, स्पेन, यूनाइटेड किंगडम इत्यादि 10 देशानां युवानः सम्मिलिताः। एतदवसरे प्रसारभारत्याः अध्यक्षः नवनीत कुमार सहगलः उक्तवान् यत् इयं प्रतियोगिता अतः अपि महत्वपूर्णा अस्ति यतोहि स्वसंघर्षशील कार्यकाले इमे स्वकीयां कलात्मकताम् अपि प्रदर्शयन्ति। ये प्रदर्शनी न केवल दोनों देशों के बीच अच्छे संबंधों को दर्शाती है, बल्कि ये प्रदर्शनी जो फोटोग्राफी का एक जो मीडिया की फोटोग्राफी है, जो कि एक प्रेस की फोटोग्राफी है, जो कि बहुत चैलेंजिंग में, बहुत चैलेंजेस के बाद वो फोटोग्राफ आते हैं। और ये जो फोटोग्राफ एंड्रेस टेनिन है, जिनकी याद में ये एग्जीबिशन की जाती है, वो युद्ध को कवर कर रहे थे। युद्ध को कवर करते हुए ही उनकी मृत्यु हुई। तो ये रिस्क जो हैं और रिस्क से जो अच्छा प्रोडक्ट निकल के आ रहा है, जो अच्छे फ़ोटोग्राफ निकल के आ रहे हैं, इतना जो रिस्क लेकर उन्होंने फ़ोटोग्राफ लिए थे, उसको ये दर्शाता है। ये न केवल उनकी हिम्मत, जो हमारे फ़ोटो जर्नलिस्ट हैं, न केवल उनकी हिम्मत को दिखाता है, बल्कि उनकी जो एक कला है, उनका जो एक आर्टिस्टिक वर्क है, उसको भी दर्शाता है। केन्द्र प्रशासनस्य आयुष्मान भारत योजना अद्य प्रभृति देहल्यां प्रवर्तेत। आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजनां देहल्यां प्रवर्तनाय केन्द्रस्य देहल्याः च प्रशासनम् अन्तरा अद्य सन्धिपत्रं हस्तान्तरितं स्यात्। एतद् योजनान्तर्गतं निर्धारित चिकित्साव्ययस्य 60% केन्द्रप्रशासनं, 40% च देहली प्रशासनं वक्ष्यति। देहल्या योजनायाः प्रवर्तनेन लाभार्थी 5 लाख राशेः वार्षिकं स्वास्थ्यव्ययं प्राप्स्यति। देहली आयुष्मान भारत योजनां प्रवर्तकेषु 34तमं राज्यं भविष्यति। अवधेयमस्ति यत् देहली निर्वाचन प्रचारकाले प्रधानमंत्री नरेन्द्र मोदी प्रशासने सिद्धे सति आयुष्मान भारत योजनां प्रवर्तनाय घोषणां कृतवान् आसीत्। विशेषमस्ति यत् देशस्य अन्य राज्यानां लाभार्थिनो अपि योजनायाः आयुष्मान पत्रकेण देहल्याम् उपचारं कारयितुं सक्षमा भविष्यन्ति। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः ह्यः सिद्धार्थनगरस्य यात्रां कृतवान्। एतदवसरे मुख्यमंत्री एकां जनसभां सम्बोधयन् शिक्षायाः महत्त्वं प्रकाशितवान्। तेन उक्तं यत् शिक्षा सदैव भवज्जीवने किमपि भद्रतरं परिवर्तनं करोति, अथापि शिक्षायां विहितः निवेशः कदापि व्यर्थं न जायते। एतेन सहैव असौ विगत 10 वर्षेषु प्रधानमंत्री नरेन्द्र मोदिनः नेतृत्वस्य प्रशंसां कुर्वन् उक्तवान् यत् विगत 10 वर्षेषु भारतं परिवर्तितम्। इदानीम् एकस्य नवीन भारतस्य दर्शनं भवति। चैत्र नवरात्रस्य अष्टम्यां मन्दिरेषु भक्तसम्मर्दः दरीदृश्यते। मन्दिरेषु मातृजयकारोद्घोषेषु श्रद्धालवः पूजार्चने संव्रताः सन्ति। तत्रैव गृहेषु भक्ताः नवरात्रस्य विशेषतः उपासनां कुर्वन्ति। राजधान्यां देहल्यां स्थिते झण्डेवालान् मन्दिरे प्रातःकालीनाम् आरतीं कुर्वन्ति। तत्रैव देहली स्थिते छतरपुर मन्दिरे अपि भक्तेषु महान् उत्साहः लक्षितः। भक्ताः प्रातःकालादेव मातुः दर्शनाय पङ्क्तिबद्धाः सन्ति। भक्ताः दुर्गामातुः आराधनां कुर्वन्ति। एतदवसरे घण्टा शङ्खध्वनिभिः वातावरणं भक्तिमयम् अभूत्। नवरात्रस्य अष्टमदिनम् अत्यन्तं विशेषं भवति, यद्धि महाष्टमी उत अष्टमी इति नाम्ना प्रसिद्धम्। दुर्गामातृत्वेन अष्टमशक्तिः महागौरी अस्ति।
IPL 20-प्रतिविंशति स्पर्धायां ह्यः मुम्बै इण्डियन्स् इत्येतत् दलं लखनौ सूपर् जायण्ट्स् दलेन 12 धावनाङ्कैः पराभूतम्। तत्रैव अद्य क्रीडाद्वयं क्रीडेत्। प्रथमा तावत् चेन्नई सूपर् किङ्ग्स् इत्येतस्य दिल्ली कैपिटल्स् इति दलं विरुध्य, द्वितीया च क्रीडा पंजाब किङ्ग्स् इत्येतस्य राजस्थान रॉयल्स् दलं विरुध्य सायङ्काले स्यात्। प्रियाः वीक्षकाः, प्रवाहि संवाद गीतादि संवलितः संस्कृतपत्रिका कार्यक्रमः वार्तावली इति अद्य सायं 6:30 प्रसरेत् इति। अतोपि पुनः प्रसारणकाङ्क्षया सर्वेषां पुरतः भविष्यति। अथ इदानीं भवन्तः एतत् कार्यक्रमान्ते एव श्वः रविवासरे प्रातः 6:30 पुनः सारितम् अवलोकयितुं सन्नद्धाः सन्तु। जब हम कोई स्तोत्र पढ़ते हैं या सुनते हैं तो उसका हमारे जीवन पर, हमारे मन पर बहुत ही पॉजिटिव इम्पैक्ट पड़ता है, बहुत ही प्रभाव पड़ता है। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।